जय श्रीराम जय श्रीराम। ओं मुञ्चामि त्वा हविषा जीवानाय कमघ्नात यक्ष्मादुतराध यक्ष्मात् ग्राहि जग्राहय धीवै तथेनन्तस्य इन्द्राग्ने प्रमोमुत्तमेनं यदेशितायुरो इति वा परेत यदिमृत्योरन्तिकन् नित एव तमहारामे निरृतेरपस्तादुदारुषमेनं शतशाराधाय सहस्रक्षेण शतासारथेन शतायुषा हविसहर्षमेनं शतयेतेमं शरदो न याति इन्द्रो विश्वस्य दुरितस्य पारं शतञ्जेव शरदो वर्धमानः शतं हेमन्तच्छतमो वसन्तान् शतमिन्द्राग्ने सवित्रा बृहस्पतिषु शतायुषः विषेमं पुनर्दवः आहार्षान्त्वा विधन्त्वा पुनरागः पुनर्नव सर्वाङ्गसर्वन्ते चक्षुसर्वसर्वमयुक्षिते द्विदम् ॐ मुञ्चामि त्वा हविषा जीवानाय कमघ्नात यक्ष्माधुतराज यक्ष्मात् ग्राहि जग्राहय दीवै तदेनन्तस्य इन्द्राग्रिप्रमोमुत्तमेनं यदेक्षितायुरो यदि वा परेतु यदिमृत्युरन्तिकन्नित एव तमाहारामि निरुतेरुपस्तातु दारुषमेनं शतशारदाय सहस्रक्षेण शतसारथेन शतायुषा हविसहर्षमेनं शतयस्तितेमं शरदो न याति इन्द्रो विश्वस्य दुरितस्य पारं शतञ्जेव शरदो वर्धमानः शतं हेमन्तं छत्तं वसन्तान् शतमिन्द्राग्निसविता बृहस्पतिषु शतायुषः विषेमं पुनर्दः आहार्षन्तव विदन्त्वा पुनरागः पुनर्नवः सर्वाङ्गसर्वन्ते चक्षुस्सर्वसर्वमये श्रुते द्विदम् ॐ मुञ्चामि त्वा हविषा जीवानाय कमघ्नात यक्ष्मादुतराज यक्ष्मात् ग्राहि जग्राहय धीवै तथेनन्तस्य इन्द्राग्रे प्रमोमुत्तमेनं यदिक्षितायुर्यदि वा परेतु यदिमृत्युरन्तिकन्नित एव तमहारमे निरुते रूपस्तातु दारुषमेनं शतशारदाय सहस्रक्षेण शतसारथेन शतायुषः विषासहर्षमेनं शतयेतेमं शरदो न याति इन्द्रो विश्वस्य दुरितस्य पारम् शतञ्जेव शरदो वर्धमानः शतं हेमन्तत्वच्चतं वसन्तान् शतमिन्द्राग्निसवित्रा सविता बृहस्पतिषु शतायुषः विषेमं पुनर्दः अहार्षन्तवा विदन्त्वा पुनरागः पुनर्नवः सर्वाङ्गसर्वन्ते चक्षुस्सर्वसर्वमयुक्षते द्विदम् ॐ मुञ्चामि त्वा हविषा जीवानाय कमघ्नात यक्ष्मादुतराज यक्ष्मात् ग्राहि जग्राहय दीवै तथेनन्तस्य इन्द्राग्रि प्रमोमुत्तमेनं यदीक्षितायुरो यदि वा परेतु यदिमृत्योरन्तिकन्नित एव तमहारमि निरुतेरुपस्तादु दारुषमेनं शतशारदाय सहस्रक्षेण शतसारथेन शतायुषः हविसहर्षमेनं शतयेतेमं शरदो न याति इन्द्रो विश्वस्य दुरितस्य पारं शतञ्जेव शरदो वर्धमानः शतं हेमन्तं छत्तमं वसन्तान् शतमिन्द्राग्निसविता बृहस्पतिषु शतायुषः विषेमं पुनर्दः आहार्षन्तवा विधन्त्वा पुनरागः पुनर्नव सर्वाङ्गसर्वन्ते चक्षुस्सर्वसर्वमये मायोक्षते द्विदम्। जय श्रीराम जय श्रीराम।